श्रीमध्वाचार्यकृत द्वादशस्तोत्रं प्रथमस्तोत्रं। वन्दे वन्द्यं सदानन्दं वासुदेवं निरञ्जनम् इन्दिरापतिमाद्यादि वरदेश वरप्रदम्। नमामि निखिलाधीश किरीटाघृष्टपीठवत् हृत्तमहासमनेर्काभं श्रीपतेः पादपङ्कजम्। जम्बूनादाम्बराधारं नितम्बं चिन्त्यमीशितुः स्वर्णमञ्जीरसंवीतम् आरूढं जगदम्बया। उदरं चिन्त्यम् ईशस्य तनुत्वेऽपि अखिलम्बरम्। वलित्रयाङ्कितं नित्यम् आरूढं श्रियैकया। स्मरणीयमुरो विष्णोः इन्दिरावासमुत्तमैः वर इन्दिरावासमीशितुः। इन्दिरावासमुत्तमम् अनन्तम् अन्तवदिव भुजयोरन्तरङ्गतम्। शङ्खचक्रगदापद्मधरा चिन्त्या हरेः भुजाः पीनावृत्ता जगद्रक्षा केवलोद्योगिनो निशम्। सन्ततं चिन्तयेत्कण्ठं भास्वत्कौस्तुभभासकम्। वैकुण्ठस्याखिला वेदा उद्गीर्यन्ते निशं यतः। स्मरेतयामिनीनाथ सहस्रमितकान्तिमत् भवता पापनोदीड्यं श्रीपतेः मुखपङ्कजम्। पूर्णानन्यसुखोद्भासिम् अन्धस्मितमधीशितुः गोविन्दस्य सदा चिन्त्यं नित्यानन्दपदप्रदम्। स्मरामि भवसन्तापहानिदामृतसागरं पूर्णानन्दस्य रामस्य सानुरागावलोकनम्। ध्यायेदजस्रमीशस्य पद्मजादिप्रतीक्षितं भ्रूभङ्गं परमेष्ट्यादि पददायि विमुक्तिदम्। सन्ततं चिन्तयेनन्तम् अन्त्यकाले विशेषतः नैवोदापुः गृणन्तो तं यद्गुणानाम् अजादयः।